राम राम राम। सुप्रभातं सर्वेभ्यः। अद्य कृदन्ताः इत्यत्र अग्रिमभागं पश्यामः। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। अद्य कृदन्ताः इति विषये पश्यामः। पूर्वं किं किम् अस्माभिः ज्ञातं तस्य एकवारं पुनरावर्तनं कुर्मः। तत्र त्वा लेप् तुमुन् एवं डमुल् प्रत्ययाः इति अस्माभिः ज्ञाताः। तत्र एतानि सर्वाणि यदा धातोः कृते धातोः अनन्तरं पश्चात् योजिताः भवन्ति तदानीम् एते शब्दाः अव्ययाः एतानि अव्ययानि भवन्ति। सो कृत्वा उपकृत्य कर्तुं कारं कारम् एतानि सर्वाणि अपि अव्ययानि भवन्ति। तत्र कानिचन उदाहरणानि अपि अस्माभिः दृष्टानि। अत्र एतेषां रूपं केऽपि वदन्ति वा? कृपया हस्तम् उत्तोलयन्तु। प्रेमा भगिनी। नमस्ते भगिनी। नमस्ते। पठति तस्य किं रूपं भवति यदा त्वा प्रत्ययः भवति? श्रूयते वा भगिनी? श्रूयते श्रूयते। पठति पठित्वा, भवति भूत्वा, वन्दते वन्दित्वा, करोति कृत्वा, स्मरति स्मृत्वा, पृच्छति पृष्ट्वा। सम्यक्, धन्यवादः भगिनी। एवं तत्र अन्यत्र अपि किं भवति, यदा त्वा प्रत्ययः धातोः कृते त्वा प्रत्ययः भवति तदानीं कृकारः तत्र तस्य लोपः भवति, त्वा इति अवशिष्यते। ततः एवं रूपाणि भवन्ति। एवमेव ल्यप् प्रत्ययः। ल्यप् प्रत्ययस्य कः विशेषः? ल्यप् प्रत्यये यदा धातोः पूर्वम् उपसर्गः ततः परं ल्यप् प्रत्ययः भवति तदानीं त्वा प्रत्ययः न भवति, परन्तु ल्यप् प्रत्ययः भवति। यदा उपसर्गः धातोः पूर्वं भवति तदानीं ल्यप् प्रत्ययः त्वा प्रत्ययस्य परतया ल्यप् प्रत्ययः भवति इति अस्माभिः ज्ञातम्। रविशंकर महोदय रूपाणि वदतु। हरि ओम् आचार्य। हरि ओम्। प्रपठ ल्यप् किं भवति? प्रपठ्य सम्यक्। संभूय प्रवन्द्य अधिकृत्य विस्मृय विस्मृत्य प्रपृच्छ इति। एवं धन्यवादः महोदय। एवं तत्र कदा उपसर्गः धातोः पूर्वं भवति तदानीं त्वा प्रत्ययः न भवति, परन्तु ल्यप् प्रत्ययः भवति। तत्र सर्वत्र ल्यप् इत्यत्र ल पुनः पु द्वयोः अपि लोपः भवति। अनन्तरं य इति सर्वत्र योजितं भवति। एवम् अग्रिमं भवति तुमुन् प्रत्ययः। तुमुन् प्रत्यये पद्मावती भगिनी। राम राम राम। पठितुं, भवितुं, वन्दितुं, कर्तुं, स्मर्तुं, प्रष्टुं। सम्यक्, धन्यवादः भगिनी। धन्यवादः। एवं तत्र रूपाणि भवन्ति। गतपर्याये अत्र कश्चन किं संशयः इति वक्तुं शक्नुमः। संशयः आसीत् यत् तत्र बालकः पठितुं विद्यालयं गच्छति इत्यत्र कथम् इति। अत्र सामान्यतया सर्वेषु त्वा तुमुन् इत्यादिषु कर्ता एकः एव भवति, परन्तु सः अन्यानि कार्याणि यदा युगपत् करोति तदानीं
तस्य किं भवति त्वातुमुन् लेप् इत्यादि प्रत्ययाः भवन्ति। अत्र सम्प्रति बालकः पठितुं विद्यालयं गच्छति इति वाक्यम् आसीत्। तत्र किं भवति, बालकः एकः एव अस्ति, सः पठनक्रियामपि करोति गमनक्रियामपि करोति, परन्तु अत्र उद्देश्यं किम् अस्ति, पठनम् उद्देश्यम् अस्ति। तदानीं किं भवति, यद् उद्देश्यभूतम् अस्ति तस्य कृते तुमुन् प्रत्ययः भवति। So the boy does 2 actions here, and after 2 actions, after one and after the other action he does. So one action is the reason or cause for the other. Then the verb indicating the casual action, that will be tumun pratyaya. So balak uddeshabhuta kriya ya asti. पठनक्रिया अत्र पठनम् उद्देश्यम् अस्ति, अतः पठनक्रियायाः किं भवति, तुमुन् प्रत्ययः भवति। इदानीं तस्यैव वाक्यस्य कृते यदि प्रश्नरूपं प्रश्नार्थकेन प्रश्ननिर्माणं कुर्मः, बालकः पठितुं विद्यालयं गच्छति, बालकः किमर्थं गच्छति इति यदा सामान्यतया प्रश्नं कुर्मः तदानीं पठितुम् इति उत्तरं प्राप्नुमः। यत्र किमर्थम् इत्यादिकं भवति तत्र अपि तुमुन् प्रत्ययस्य प्रयोगः दृश्यते। सो यत्र उद्देश्यं भवति तत्र तुमुन् प्रत्ययः भवति इति। होप इट इज क्लियर। ततः नमुल् प्रत्ययः, ततः नमुल् प्रत्ययः, नमुल् प्रत्ययः अपि धातोः अनन्तरं भवति। प्रकाश मोहिनी भगिनी, can you hear me? Yes. Patham, patham. Patham, patham. Okay. But this will be bhavam, bhavam, bhavam. Bhava, bhavam, bhavam. Akara will be in all. It is common. Somewhere it will not come. Next one, vand. Vandam, vandam. Vandam iti bhavati va? Vandam, vandam. Or vandam. Smridhatu. Karam, karam. Samyak. Smridhatu. Ismaram, ismaram. Smaram, smaram. Samyak. Prachhadhatu. Prashtam, prashtam. Pracham, pracham. धन्यवादः भगिनी। अस्य नमुल् प्रत्ययस्य उपयोगं कदा कुर्मः अथवा when we have to use नमुल् प्रत्यय इति चेत् यत्र पौनः पुण्यार्थे अयं प्रत्ययः भवति, where we say repeatedly the क्रिया अहं चित्रं दृष्ट्वा दृष्ट्वा सन्तुष्टः इति यदि वाक्यम् अस्ति चेत् दर्शं दर्शम् इति तत्र भवति। श्रुत्वा श्रुत्वा गीतं श्रुत्वा श्रुत्वा भोजनं करोमि, गीतं श्रावं श्रावं भोजनं करोमि इति एवं रूपेण श्रुत्वा श्रुत्वा इति भवति चेत् श्रावं श्रावम् आभीक्ष्णे इति तत्र किं सूत्रानुगुणम् उक्तमस्ति। आभीक्ष्णे इत्युक्ते पौनः पुण्येन इति तदर्थः। अग्रे शत्रुशानच् इति तत्र दृष्टवन्तः। तत्र शत्रुप्रत्ययः परस्मैपदधातूनामेव भवति, शानच् प्रत्ययः आत्मनेपदधातूनामेव भवति इति अस्माभिः पूर्वं ज्ञातं। तत्र आदौ उदाहरणानि पश्यामः। अमिता भार्गव भगिनी, नमो नमः। आदौ शत्रुप्रत्ययरूपाणि वदतु। पठन्, सम्यक्। पठ्यमानः। अस्तु, शत्रुप्रत्ययरूपाणि भवति, भवन्, वन्दन्, कुर्वन्, स्मरन्,
पृच्छ पृच्छन् पृच्छन् सम्यक् शानच् शानच् पठमानः भवमानः भूयमानः भूयमानः वन्दमानः कुर्वमानः क्रियमाणः क्रियमाणः स्मरमाणः स्मर्यमाणः स्मर्यमाणः पृच्छमानः. धन्यवादः भगिनी. So here if you observe तत्र पठन् अन् तत्र वस्तुतः अत् इति अवशिष्यते, शत्रु इत्यत्र अत् इति अवशिष्यते, पुल्लिङ्गे अन् इति भवति. एवमेव अत्र शानच् प्रत्यये आन इति अवशिष्यते. यदा अत्र लिङ्गभेदेन गम्यमानः गम्यमाना गम्यमानम् इति एवं भवति. एवं तत्र किं रूपाणि भवन्ति. अत्र इतोपि कश्चन अंशः अस्माभिः ज्ञातव्यः अस्ति. सो इफ् यु अब्सर्व पठधातु परस्मैपद फॉर्म पठति पठतः पठन्ति. कर्तरि रूपाणि कथं भवन्ति? पठति पठतः पठन्ति इति भवन्ति. इदानीं तस्य शत्रुप्रत्ययरूपं कथं भवति? पठन् पठन्तौ पठन्तः. इफ् इट् इस् स्त्रीलिङ्ग पठन्ति पठन्त्यौ पठन्त्यः इति. एवम् अत्र कर्तरि यदा भवति तदानीं पठन् शत्रुप्रत्ययः भवति, पठन् पठन्तौ पठन्तः इति भवति. इदानीं पठ धातोः कर्मणि रूपाणि कथं भवन्ति? पठ्यते पठ्येते पठ्यन्ते इति कर्मणि रूपाणि भवन्ति. तदानीं कथं भवति? पठ्य इत्यस्य किं भवति? शानच् प्रत्ययः यदा भवति, यतोहि कर्मणि अस्ति अत्र, तदानीं पठ्यमानः पठ्यमानौ पठ्यमानाः इति तत्र रूपाणि भवन्ति. एवमेव गम् धातुं स्वीकुर्मः चेत् गम् धातोः शत्रुप्रत्ययरूपाणि कथं भवति? गच्छन् गच्छन्तौ गच्छन्तः, गच्छन् गच्छन्ति गच्छत् इति पुल्लिङ्गे नपुंसकलिङ्गे पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च रूपाणि भवन्ति. यदि इदानीं गच्छ गम् धातोः कर्मणि रूपाणि कथं भवन्ति? गम्यते गम्येते गम्यन्ते इति भवति. तदानीं गम्यमानः गम्यमानौ गम्यमानाः इति तत्र शानच् रूपाणि भवन्ति. इदानीम् एतदाधारेण कानिचन क्रियापदानि अहं वदामि, तस्य अभ्यासं कुर्मः. गोपालकृष्णन् महोदय. पाधातु पिबति पिबति पिबतः पिबन्ति पिबन् पिबन्तौ पिबन्तः पिब्यते पीयते पीयते पीयेते पीयन्ते पीयमानः पीयमानौ पीयमानाः. धन्यवादः महोदय. धन्यवादः. ज्योत्स्ना भगिनी. लिखति लिख धातु. लिखन् शत्रु वा? आम् शत्रु. शत्रु लिखन् लिखन्तौ लिखन्तः कर्मणि लिख्यते लिख्येते लिख्यन्ते शानच् लिख्यमानः लिख्यमानौ लिख्यमानाः. धन्यवादः भगिनी. धन्यवादः. पद्मावती भगिनी. नमस्ते भगिनी. नमस्ते. पश्यति पश्यति धातुरूपं शत्रुरूपं पश्यन् पश्यन्तौ पश्यन्तः. देन् कर्मणि दृश्यते दृश्येते दृश्यन्ते அதனால दृश्यमानः दृश्यमानौ दृश्यमानाः. सम्यक्.
धन्यवादः भगिनी। नलिनी भगिनी नमस्ते भगिनी। नमस्ते। स्मरति स्मरति शत्रुरूपं स्मरन् स्मरन्तौ स्मरन्तः कर्मणि स्मर्यते स्मर्येते स्मर्यन्ते शानस् स्मर्यमानः स्मर्यमानौ स्मर्यमानाः। धन्यवादः। धन्यवादः भगिनी। एवं तत्र किं कर्तरि अथवा परस्मैपदधातूनाम् एवं रूपाणि भवन्ति। एकं किं भवति, कर्तरि परस्मैपदधातूनां यदा कर्तरि रूपाणि भवन्ति तस्य पठन् पठन्तौ पठन्तः इति भवति। कर्मणि पठ्यते पठ्येते पठ्यन्ते इति भवति। शानच् प्रत्ययः कर्मणि एव भवति, अतः पठ्यमानः पठ्यमानौ पठ्यमानाः इति तत्र रूपाणि भवन्ति। इदानीं किं परस्मैपदधातोः अस्माभिः दृष्टं रूपाणि कथं भवन्ति इति। आत्मनेपदधातोः कथं भवति इति पश्यामः। आत्मनेपदधातौ वन्द् इति धातुः अत्र स्वीकृतः। वन्दते वन्देते वन्दन्ते इति रूपाणि अस्माभिः ज्ञातानि। तस्य इदानीं शानच् प्रत्ययः भवति चेत् आत्मनेपदधातूनां शानच् प्रत्ययः भवति इति ज्ञातम् अस्माभिः। तत्र वन्दते इत्यस्य कथं भवति, वन्दमानः वन्दमानौ वन्दमानाः इति रूपाणि भवन्ति। वन्दमानः वन्दमानौ वन्दमानाः। लभते लभ धातोः लभते इति अस्ति चेत् लभमानः लभमानौ लभमानाः इति भवति। इदानीं वन्द् धातोः कर्मणि रूपाणि सन्ति। तदानीं वन्द् य ते इति यदा योज्यते तदानीं वन्द्यते वन्द्येते वन्द्यन्ते इति कर्मणि रूपाणि भवन्ति। तदानीं किं भवति, यदा शानच् प्रत्ययः तत्र योजितः भवति तदानीं वन्द्यमानः वन्द्यमानौ वन्द्यमानाः इति शानच् प्रत्यये रूपाणि भवन्ति। इदानीम् अत्र गोपाल कृष्णन् महोदय, राम राम राम। राम राम राम। सेव् धातुः सेवते सेवेते सेवन्ते सेवमानः सेवमानौ सेवमानाः सेव्यते सेव्येते सेव्यन्ते सेव्यमानः सेव्यमानौ सेव्यमानाः। सम्यक्, धन्यवादः महोदय। एवमेव आदित्यन् महोदय। नमस्ते, राम राम। नमस्ते, राम राम राम। एधते एषते एधते एषे एष एधते महोदय, धकारः ततध। एषन्ते एषन् एषन्तेते एषन्द एधते एषन्ते एधते एधेते एधन्ते। एषते एषेते एषन्ते महोदय, इट इज एषमानः एधद एषमानौ एषमानाः एषन्त्ये एषन्त्यते एषन्त्येते एषन्यन्ते एष्यते एष्येते एष्यन्ते एष्यते एष्येते एष्यन्ते एष्यमानाः एष्यमानौ एष्यमानाः। अस्तु, धन्यवादः। तत्र राम राम, धन्योऽस्मि। एष्यमाणः तत्र नत्वं भवति, यतोहि षकारः तत्र अस्ति। एष्यमाणः एष्यमाणौ एष्यमाणाः इति कर्मणि शानच् रूपम् एवं भवति। धन्यवादः। सुधा भगिनी। नमस्कारः भगिनी। नमस्ते। लभ धातुः लभते लभेते लभ्यन्ते लभते लभन्ते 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 लभमानः लभमानौ लभमानाः लभ्यन्ते लभ्यते लभ्यते लभ्यन्ते लभ्यमानः लभ्यमानौ लभ्यमानाः। सम्यक्, धन्यवादः भगिनी। हरीन् महोदय। नमस्ते भगिनी। नमस्ते। राजते राजते
राजेते राजन्ते राजमानः राजमानौ राजमानाः राज्यते राज्येते राज्यन्ते राज्यमानः राज्यमानौ राज्यमानाः। धन्यवादः महोदय। धन्यवादः। So the difference between kartari parasmaipada dhatu and atmanepada dhatu shatra and shanach is clear, I think. अधुना तत्र शत्रुप्रत्यये अस्तु शत्रुप्रत्ययस्य लिङ्गभेदः शत्रुशानच् प्रत्ययोः लिङ्गभेदः भवति इति अस्माभिः ज्ञातं। तत्र लिङ्गभेदः कथं भवति इति चेत् पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे च दत्तमस्ति। पठन् पठन्ति पठत्, गच्छति इत्यस्य गच्छन् गच्छन्ति गच्छत्, खादति खादन् खादन्ति खादत्, धावति धावन् धावन्ति धावत्, पिबति पिबन् पिबन्ति पिबत्, नयति नयन् नयन्ति नयत् इति तत्र शत्रुप्रत्ययस्य लिङ्गत्रये एवं रूपाणि भवन्ति। एवं शानच् प्रत्यये अपि तत्र पठ्यमानः पठ्यमाना पठ्यमानम् इति भवति। तस्य रूपाणि इदानीं भवन्तः वक्तुं शक्नुवन्ति। अन्येपि हस्तम् उत्तोलयन्तु ये अवकाशं न प्राप्तवन्तः। रविशंकर महोदय। I have a doubt. In the previous one, both you have mentioned Shanach, Shanach. First should be Shatru, no? No. Go to the previous one. Previous slide. You have said for Kartri also Shanach and Karmini also Shanach. Shanach Yes. means here should come. But here you are getting only Vandamana, Vandamana. Because for Atmanepada dhatu, Shanach only happens, not Shatru. Okay. Okay. Kartri, okay. Understood. Thank you. So here I can tell the forms Mode. Pullinge, Strilinge, Napumsakalinge. You have to give one example. I missed the Okay. first one. So Gachati. Gachati. Gamyamanaha, Gamyamanau. Gamyamanaha, Gamyamana, Gamyamanam. So Pathyate, Pathyamanaha. Strilinge. Strilinge Pathyamana and Pathyamanam. Samyak. Gamyate. Gamyate. Gamyamanaha, Gamyamana, Gamyamanam. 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 Khadyate. Khadyamanaha, Khadyamanaha, Khadyamana, Khadyamanam. Dhavyate. Dhavyamanaha, Dhavyamana, Dhavyamanam. Piyate. Piyamanaha, Piyamana, Piyamanam. Niyate. Niyamanaha, Niyamana, Niyamanam. सम्यक्, धन्यवादः महोदय। धन्यवादः। सो एवं तत्र यदा परस्मैपदधातूनां कर्मणि यदा शानच् प्रत्ययः भवति तदानीं पठ्यमानः पठ्यमाना पठ्यमानम् इति एवं तत्र रूपाणि भवन्ति। सो शत्रुप्रत्ययः कदा भवति? परस्मैपदधातूनामेव शत्रुप्रत्ययः भवति। तदानीं पठन् पठन्ति पठत् इति रूपाणि भवन्ति। शानच् प्रत्ययः आत्मनेपदधातूनामेव भवति। तदानीं वन्दमानः वन्दमानौ वन्दमानः वन्दमाना वन्दमानम् इति भवति। परस्मैपदधातोः कर्मणि कर्मणि यदा पठ्यते पठ्यते पठ्यन्ते इति रूपाणि भवन्ति तदानीं किं भवति? शानच् प्रत्ययः भवति। तदानीं पठ्यमानः पठ्यमाना पठ्यमानम् इति रूपाणि भवन्ति। एवमेव आत्मनेपदधातूनां कर्मणि वन्द्यते वन्द्येते वन्द्यन्ते कर्मणि रूपाणि। तत्र कर्मणि शानच् प्रत्ययः भवति चेत् वन्द्यमानः वन्द्यमाना वन्द्यमानम् इति रूपाणि भवन्ति। रश्मि भगिनी। Namaste Bhagini. Namaste. First I have one question. Yes. If we have, normally verbs don't have lingas, right?
Yes. Now with Shanach and Shatru, we are getting lingas. So if we have, say, Vandati, then what will be the different forms? Because normally is or Gachati, say Gachati, Gachatah, Gachanti, right? Now we are saying that the Prathama Purusha Ekavachanam is Gachanti. So then what will be the other forms? So whenever, as mentioned earlier, when Shatru Pratyaya happens, then Patan, it will be the Namapada. Patan iti bhavati chet, Patan, Patantau, Patantaha, Patantam, Patantau, Patataha. Like Bhavat Shabda. The forms will become similar to Bhavat Shabda. In Strilinga, Patanti, Patantyau, Patantyaha. Similar as Nadi Shabda. Okay. So in the same way, Vandamanaha, Vandamanau, Vandamanaha, Akaranta Rama Shabda, Vandamana, Akaranta Strilinga Shabda, Vandamanam, Akaranta Napumsakalinga Shabda. In the same way, the Rupas will happen. So with Shanach and Shatru Pratyaya, they are instead of becoming Avyayas, they are becoming Namapadas. Yes, yes. Okay, okay. So here you can say the Pullinga, Strilinga and Napumsakalinga Rupas. Can you do the first one for me, please? Okay. Vandate. Vandamanaha, Vandamana, Vandamana, Vandamanam. Labhyamanaha, Labhyamana, Labhyamanam. Labhamanaha, Labhama. Labhamanaha, Labhamana, Labhamanam. Sevate. Labhamanam. Labhamanam. Sevate. Sevamanaha, Sevamana, Sevamanam. Manam. Manam. Sorry. Yadyate. Edhate. Yedate. Yedate. Yedamana. Manaha. Yedhamana. Yedhamanam. Ikshate. Ikshate. Ikshamanaha. Ikshamana. Ikshamanam. Prekshate. Preshate. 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 Preshamanaha. Prekshamana. Prekshamanam. Dhanyavadah Bhagini. Thank you. Atra kutra natvam bhavati iti asmabhihi bahuda shrutamasti. Yatra rephaha shakaraha punaha rikaraha ruturashanam iti tatra sutram yatha shrutam uchcharana sthaneshu. Tatra rikaraha rephaha shakaraha yatra bhavati tatra natvam bhavati. So here the ana will become ana. So why in the, if we split the ksha letter, k plus sh becomes ksha. So there is shakara is there. That's why manaha, ikshamanaha, ikshamana, ikshamanam. In the same way, preshamanaha, preshamana, preshamanam. Iti tatra atmanepada धातूनां शानच् प्रत्यय रूपाणि एवं भवन्ति. कर्तरि शानच् रूपाणि. So now we have to check the कर्मणि रूपाणि. कर्मणि forms of शानच्. तत्र वन्दते इति अस्ति चेत् वन्द्यते, लभते लभ्यते, सेवते सेव्यते, एधते एध्यते, ईक्षते ईक्ष्यते, प्रेषते प्रेष्यते इत्यादीनि कर्मणि रूपाणि. अस्य इदानीं किं वदामः, शानच् रूपाणि वदामः. दिविजा भगिनी. नमस्ते. नमस्ते. वन्द्यते, वन्द्यमानः, वन्द्यमाना, वन्द्यमानम्. लभ्यते, लभ्यमानः, लभ्यमाना, लभ्यमानम्. सेव्यते, सेव्यमानः, सेव्यमाना, सेव्यमानम्. एध्यते, एध्यमानः, एध्यमाना, एध्यमानम्. ईक्ष्यते, ईक्ष्यमाणः,
ईक्षमाणा ईक्षमाणं प्रेष्यते प्रेष्यमाणः प्रेष्यमाणा प्रेष्यमाणम् सम्यक्, धन्यवादः भगिनी। रूपाणि पश्यामः। वन्द्यमानः वन्द्यमाना वन्द्यमानं, लभ्यमानः लभ्यमाना लभ्यमानम्, एवं तत्र रूपाणि भवन्ति। कः व्यत्यासः इत्युक्ते अत्र यकारः योजितः भवति। तत्र पूर्वं वन्दमानः इति आसीत्, कर्मणि वन्द्यमानः इति भवति। एषः व्यत्यासः अस्माभिः ज्ञातव्यः। अग्रे एकं शब्दं पश्यामः, शब्दरूपाणि कथं भवन्ति इति। तत्र अकारान्त रामशब्दवत् शानच् प्रत्ययरूपाणि भवन्ति। रामः रामौ रामाः इति यथा भवति तद्वत् पठ्यमानः पठ्यमानौ पठ्यमानाः, एवं पठ्यमानं पठ्यमानौ पठ्यमानाः, पठ्यमानान् पठ्यमानेन पठ्यमानाभ्यां पठ्यमानैः इति रामशब्दवत् तत्र रूपाणि भवन्ति। परन्तु शत्रुप्रत्ययरूपेषु कश्चन व्यत्यासः भवति। कथम् इति तत्र भवत् शब्दवत् एव भवन्ति रूपाणि। एकम् उदाहरणम् अत्र पश्यामः। अशोक महोदय नमस्ते, पाठयामि, अनुवदतु। तकारान्तः पुल्लिङ्गः पचत् शब्दः। तकारान्तः पुल्लिङ्गः पचत् शब्दः। पचन् पचन्तौ पचन्तः। पचन् पचन्तौ पचन्तः। हे पचन् हे पचन्तौ हे पचन्तः। हे पचन् हे पचन्तौ हे पचन्तः। पचन्तं पचन्तौ पचतः। पचन्तं पचन्तौ पचतः। पचता पचद्भ्यां पचद्भिः। पचता पचद्भ्यां पचद्भिः। पचते पचद्भ्यां पचद्भ्यः। पचते पचद्भ्यां पचद्भ्यः। पचतः पचद्भ्यां पचद्भ्यः। पचतः पचद्भ्यां पचद्भ्यः। पचतः पचतोः पचताम्। पचतः पचतोः पचताम्। पचति पचतोः पचत्सु। पचति पचतोः पचत्सु। धन्यवादः। धन्यवादः। एवं तत्र रूपाणि भवन्ति। इदानीं पठ् धातोः यदा शत्रुप्रत्ययः भवति पठत् इति भवति। रूपाणि अपि पठन् पठन्तौ पठन्तः, हे पठन् हे पठन्तौ हे पठन्तः, पठन्तं पठन्तौ पठतः, पठता पठद्भ्यां पठद्भिः, पठते पठद्भ्यां पठद्भ्यः, पठतः पठद्भ्यां पठद्भ्यः, पठतः पठतोः पठतां, पठति पठतोः पठत्सु इति रूपाणि भवन्ति। यदा एवं रूपाणि वयं प्राप्नुमः तदनुगुणं वाक्येषु अपि प्रयोगः शक्यते। उदाहरणार्थं पठन् बालकः गच्छति, पठन्तं बालकम् आह्वयतु, पठता बालकेन सह अहं लिखामि, पठते बालकाय फलं ददातु, पठतः बालकात् अहं शिक्षामि, पठतः बालकस्य नाम अशोकः, पठति बालके मयि स्नेहः अस्ति। एवं तत्र द्विवचन अपि वाक्यानि कर्तुं शक्नुमः, बहुवचने अपि वयं वाक्यानि कर्तुं शक्नुमः। इदानीम् उदाहरणानि पश्यामः। सो अत्र कदा भवति वर्तमानं वर्तमानकाले अस्य उपयोगः भवति। कयोः शत्रु पुनः शानच् प्रत्ययोः वर्तमाने वर्तमानकालिकौ एतौ प्रत्ययौ एवमेव कर्तारं सूचयतः। कर्ता किं करोति इति कर्तारम् एते सूचयतः। तत्र उदाहरणं बालः लिखति पठति च। एकः एव बालकः क्रियाद्वयं कुर्वन् अस्ति। कथं तत्र
वाक्यं भवति बालकः लिखन् पठति प्रेजेंट कंटिन्यूस लिखन् पठति बालकः लिखन् पठति एवमेव सा ग्रामं गच्छन्ती मार्गे मित्रं दृष्टवती तत्र ग्रामं प्रति गच्छन्ती अस्ति गमनसमये किं पश्यति गच्छन्ती मित्रं दृष्टवती इति तत्र उदाहरणं भवति पतत् यानं पश्य पतत् इदानीं फालिंग डाउन सो पतत् यानं पश्य किमर्थं पतत् इति अस्ति यानम् इति नपुंसकलिङ्गशब्दः अतः पतत् यानं पश्य पठन्तं बालकम् आह्वयतु पठन्तं बालकम् आह्वयतु यदि स्त्रीलिङ्गे अस्ति चेत् पठन्तीं बालिकाम् आह्वयतु पठन्तीं बालिकाम् आह्वयतु लिखन्त्याः बालिकायाः नाम कौसल्या लिखन्त्याः बालिकायाः नाम कौसल्या यदि पुल्लिङ्गे अस्ति चेत् लिखतः बालकस्य नाम रमेशः लिखतः इति भवति षष्ठी एकवचनं लिखतः बालकस्य नाम कौसल्या इति तत्र वाक्यानि वयं कर्तुं शक्नुमः सो बालकः लिखन् पठति while writing he reads इति तस्य अर्थः भवति एवमेव सा ग्रामं गच्छन्ती मार्गे मित्रं दृष्टवती she saw the friend while going on her way to the village एवं एतानि शत्रुप्रत्ययस्य उदाहरणवाक्यानि भवन्ति शानच् प्रत्यये कथं भवति बालः देवं वन्दते गायति च देवं नमस्करोति एवं गायति अपि अथवा स्तुतिं करोति बालः देवं वन्दमानः गायति देवं वन्दमानः गायति एवं निर्धना स्त्री धनं लभमाना नितरां तुष्यति निर्धना स्त्री धनं लभमाना नितरां तुष्यति a poor woman rejoice while getting wealth dhanam labhamana while getting wealth she rejoice एवमेव देवं सेवमानाय बालकाय फलं देहि अत्रापि किम् अस्माभिः ज्ञातं पूर्वं रामशब्दवत् रूपाणि भवन्ति बालकाय इति चतुर्थी विभक्तिः अस्ति चेत् किं भवति दा धातोः क्रियापदं ददाति इति तत्र क्रियापदम् उपयुज्यते इति अस्माभिः ज्ञातम् अतः देवं सेवमानाय बालकाय फलं देहि वर्धमानां लतां पश्यतु लता नाम क्रीपर् सो डे बै डे सा किं जायमाना अस्ति वर्धमाना अस्ति सो वर्धमानां लतां पश्यतु लताम् इति द्विवचने अतः वर्धमानाम् इति भवति स्त्रीलिङ्गे द्विवचनरूपम् विराजमाने गोपुरे ध्वजः अस्ति विराजमाने गोपुरे देवालयेषु वयं गोपुरं पश्यामः सः गोपुरः राजते शैनिंग इत्यस्मिन् अर्थे विराजमाने गोपुरे ध्वजः अस्ति इति एवं शानच् प्रत्ययस्य वाक्यानि भवन्ति सो शत्रु एंड शानच् the both when the both pratyas will come after the dhatu then it will be it becomes namapada once it is namapada then linga vibhakti linga bheda will be there so according to the linga the forms will be in all vibhakti forms it applies supratyaya applies there so vayam saptasu विभक्तिषु अपि रूपाणि तत्र शत्रुशानच् प्रत्ययोः भवन्ति सो अग्रे त एंड तवतु
प्रायः वयं तवतु प्रत्ययस्य रूपाणि बहुधा उपयोगं कुर्मः। गतवान्, क्रीडितवान्, दृष्टवती, पृष्टवती इत्यादीनि उदाहरणानि। तत्र शत्रु and शानच् are वर्तमानकालिकौ प्रत्ययौ. त and तवतु represent भूतकाल. गतवान् इति भूतकालं सूचयतः. So when धातोः त and तवतु प्रत्यय happens, तदानीं किं भवति? त इत्यत्र ककारः, ककारस्य लोपः भवति. तवतु इत्यस्यापि ककारः पुनः उकारस्य लोपः भवति. तदानीं किं भवति? गम् धातुः, उदाहरणम् अत्र स्वीकृतं. गम् धातुः, तत्र गम् इति आसीत्, तत्र मकारस्यापि लोपः भवति. गम् त इति इत्यत्र केवलं तकारः, ककारस्य लोपः भवति, तकारः अवशिष्यते. तदानीं गतः, गत इति वस्तुतः भवति. तदानीं पुल्लिङ्गे यदा सुप्रत्ययः योज्यते तदानीं गतः इति पुल्लिङ्गे रूपं प्राप्नुमः. एवमेव तवतु भवति चेत् तवतु इत्यत्र वत् इति अवशिष्यते. तदानीं गतवत् इति भवति. पुल्लिङ्गे गतवान् इति पुल्लिङ्गे भवति. सो पठति इत्यस्य आदौ त प्रत्यय रूपाणि पश्यामः. पठितः, पठितः, भूतः, भू इति धातुः भूतः, वन्दितः, कृतः, स्मृतः, पृष्टः इति तत्र त प्रत्ययस्य रूपाणि भवन्ति. यदा तवतु भवति तदानीं पठितवान्, भूतवान्, वन्दितवान्, कृतवान्, स्मृतवान्, पृष्टवान् इति तत्र तवतु प्रत्ययस्य रूपाणि भवन्ति. एतानि अत्र यानि दत्तानि तानि सर्वाणि अपि पुल्लिङ्गे एव सन्ति रूपाणि. If when the linga bheda happens, for example tavatu, if we see pat dhatoh tavatu रूपाणि पश्यामः चेत् पठितः is पुल्लिङ्ग, पठिता स्त्रीलिङ्ग, पठितं नपुंसकलिङ्ग, भूतः भूता भूतं, वन्दितः वन्दिता वन्दितं, कृतः कृता कृतं, स्मृतः स्मृता स्मृतं, पृष्टः पृष्टा पृष्टम् इति तत्र लिङ्गभेदः भवति. For these are the ta. When ta pratyaya happens, then when tavatu pratyaya happens, तदानीमपि लिङ्गभेदः अस्ति. Examples: पठितवान्, पठितवती, पठितवत्, भूतवान्, भूतवती, भूतवत्, वन्दितवान्, वन्दितवती, वन्दितवत्, कृतवान्, कृतवती, कृतवत्, स्मृतवान्, स्मृतवती, स्मृतवत्, पृष्टवान्, पृष्टवती, पृष्टवत् इति तत्र लिङ्गभेदे सति त्रिषु लिङ्गेषु अपि रूपाणि त पुनः तवतु प्रत्ययस्य रूपाणि भवन्ति. अत्र खादति कानिचन उदाहरणानि पश्यामः. खाद इति धातुः, खादति इति क्रियापदं प्राप्नुमः. यदा तवतु प्रत्ययः भवति तदानीं खादितवान्, खादितवती, खादितवत्. प्रच्छ इति धातुः पृच्छति इति क्रियापदं भवति. ततः तत्र सन्धिकार्यानन्तरं पृष्टवान् इति भवति. पृष्टवान्, पृष्टवती, पृष्टवत्. श्रु इति धातुः, श्रु इति धातुः शृणोति इति लट्लकाररूपं. श्रुतवान्, श्रुतवती, श्रुतवत्. एवमेव दा धातुः ददाति इति क्रियापदं. दत्तवान्, दत्तवती, दत्तवत्. ज्ञा धातुः जानाति इति भवति. ज्ञातवान्, ज्ञातवती, ज्ञातवत्. आह्वयति, आह्वयति, आङ् इति उपसर्गः, हू इति धातुः आहूतवान्, आहूतवती, आहूतवत् इति तत्र
रूपाणि भवन्ति। गच्छति इत्यस्य लिङ्गं नास्ति, but when the ta or tavatu pratyaya happens, so for example here khaditavan, so khaditavan is pullinga, then the forms will be खादितवान्, खादितवन्तौ, खादितवन्तः इत्येव भवन्ति। कदा पुल्लिङ्गः कदा स्त्रीलिङ्गः इति चेत् बालकः खादितवान् इति, बालकः इति वाक्ये प्रयोगः अस्ति चेत् बालकः फलं खादितवान्, बालिका फलं खादितवती, मित्रं फलं खादितवत् इति तत्र वाक्येषु प्रयोगः एवं भवन्ति। बालकौ गतवन्तौ द्विवचने चेत् बालकौ गतवन्तौ, बालिके गतवत्यौ, मित्रे गतवन्ति इति भवति। तत्र नपुंसकलिङ्गे रूपाणि भिन्नानि भवन्ति, तानि रूपाणि अग्रिमकक्षायां पश्यामः। एवमेव बहुवचने चेत् बालकाः गतवन्तः, बालिकाः गतवत्यः इति एवं वचने अपि तत्र भेदः भवति। इदानीं त प्रत्ययस्य रूपाणि यदा पश्यामः, खादति इति अस्ति, खादितः, खादिता, खादितं, पृष्टः, पृष्टा, पृष्टं, श्रुतः, श्रुता, श्रुतं, दत्तः, दत्ता, दत्तं, ज्ञातः, ज्ञाता, ज्ञातं, पृष्टः आह इति अस्ति, आहूतः, आहूता, आहूतं, क्षम्यताम्, आहूतः, आहूता, आहूतम् इति तत्र त प्रत्ययः यदा भवति तदानीं रूपाणि एवं भवन्ति। इदानीम् उदाहरणानि पश्यामः। सो पठति इत्यत्र किं भवति? पठितवान्, गच्छति, गतवान्, लिखति, लिखितवान्, एतानि रूपाणि अस्माभिः ज्ञातानि। इदानीं तस्यैव परिवर्तनाभ्यासं कुर्मः। आदौ परिवर्तनाभ्यासं कुर्मः। उषा भगिनी। आं गुरुजी, नमो नमः। नमो नमः। बालकः श्लोकं पठति। बालकेन श्लोकं पठ्यते। सामान्य पठति इत्यस्य परिवर्तनं तवतु प्रत्यये आदौ। बालकः श्लोकं पठितवत्। पठितवान्। पठितवान्। बालकः श्लोकं पठितवान्। युवकः कार्यालयं गच्छति। युवकः कार्यालयं गतवान्। मातामही कथं ब्रवीति। ब्रवीति मतलब क्या होता है गुरुजी? वदति इत्येव अर्थः। ब्रूयि इति धातुः वदति। मातामही कथां उक्तवती। सम्यक्। सा पुस्तकं पश्यति। सा पुस्तकं दृष्टवती। सम्यक्, धन्यवादाः भगिनी। धन्यवादः गुरुजी, नमो नमः। नमो नमः। एवं तत्र किं भवति? पठति कथं परिवर्तितं भवति? पठितवान्, गच्छति, गतवान्, ब्रवीति तत्र स्त्रीलिङ्गे अस्ति, अतः उक्तवती इति भवति। पश्यति, दृष्टवती, सा इति अस्ति, अतः स्त्रीलिङ्गे दृष्टवती इति भवति। अत्र सर्वं किम् अस्ति? भूतकालमेव सूचयति। पठितवान्, गतवान्, उक्तवती, दृष्टवती, अत्र भूतकाले वाक्यानि अत्र सन्ति। इदानीं तवतु प्रत्ययवाक्यानि यानि सन्ति, यानि अस्माभिः परिवर्तितानि, तेषां वाक्यानाम् इदानीं त प्रत्यये परिवर्तनं करणीयं। त प्रत्यये परिवर्तनीयम् इति चेत् तत्र नियमः कः भवति? त पुनः तवतु प्रत्ययोः कश्चन नियमः अस्ति। कः इति चेत् तवतु प्रत्ययः कर्तरि यदा भवति, कर्तरि प्रयोगे तवतु प्रत्ययस्य उपयोगः भवति। त प्रत्ययस्य कर्मणि प्रयोगे उपयोगः भवति। सो कर्तरि कर्मणि नियमः अस्माभिः ज्ञातः अस्ति। कः नियमः? इन् कर्तरि
कर्ता should be always in प्रथमा विभक्ति, प्रथमा विभक्तौ भवेत्। क्रियापदं कर्मपदं द्वितीया विभक्तौ। क्रियापदं किं करोति? कर्तारम् अनुसरति। क्रियापद follows the कर्ता। सो अतः अत्र किं भवति? इदानीं बालकः इति अस्ति, बालकः पुल्लिङ्गे एकवचने अस्ति, सो पठितवान् इति भवति। बालकौ श्लोकं पठितवन्तौ, बालकाः श्लोकं पठितवन्तः इति कर्तृनुगुणं क्रियापदस्य परिवर्तनं भवति। Whereas when we convert the same sentence into कर्मणि, कर्मणि परिवर्तनीयम् इति चेत् कर्मणि कः नियमः अस्ति? कर्ता should be in तृतीया विभक्ति, कर्मपद in प्रथमा विभक्ति, प्रथमा विभक्ति। क्रियापदं किं करोति? क्रियापदं कर्मपदम् अनुसरति, क्रियापदं किं करोति? कर्मपदम् अनुसरति। अतः अत्र किम् अस्ति? श्लोकः इति यदस्ति तत् किं भवति? श्लोक इति पुल्लिङ्गशब्दः, सो इन् प्रथमा विभक्ति श्लोकः इति भवति। तदानीं श्लोकः पठितः, पुल्लिङ्गे अस्ति इति कारणतः श्लोकः पठितः इति भवति। इदानीं तस्य परिवर्तनं नलिनी भगिनी। नमस्ते भगिनी। नमस्ते भगिनी, एक संशयः। अत्र गच्छन्ति मार्गे इति उक्तवती, अत्र गच्छन्ति मार्गे इति कर्ता एव अनुसरति खलु? तत्र पूर्वस्मिन् वाक्ये वा? पूर्वं स्लैड्। तत्र गच्छन्ति इति दीर्घः अस्ति, अत्र सो अत्र तु अत्र क्रियापदं गच्छन्ति इति ह्रस्वः अस्ति चेत् क्रियापदं, ति इत्यत्र दीर्घः अस्ति चेत् तदानीं नामपदं भवति। व्यत्यासः एवं ज्ञातव्यः। नामपदं किं स्त्रीलिङ्गे, स्त्रीलिङ्गे। अस्तु अस्तु, ओके, धन्यवादः। अत्र युवकः कार्यालयं गतवान्, युवकेन कार्यालयः गतः। युवकेन कार्यालयः गतः, सम्यक्। अस्तु, नेक्स्ट् वन्। मातामही कथाम् उक्तवती, मातामह्याः कथा, मातामह्या कथा उक्ता, सम्यक्। सा पुस्तकं दृष्टवती, तया पुस्तकं दृष्टं। सम्यक्, धन्यवादः भगिनी। So here if you observe here, so कार्यालयः it is पुल्लिङ्ग, so गतः इति पुल्लिङ्गे अस्ति, कथा इति स्त्रीलिङ्गे अस्ति, अतः उक्ता इति स्त्रीलिङ्गे, पुस्तकम् इति नपुंसकलिङ्गे अस्ति, अत्र दृष्टम् इति नपुंसकलिङ्गे अस्ति, अतः so one in the and tavatu, tavatu for कर्तरि प्रयोग, त for कर्मणि प्रयोग। अत्र कर्तरि प्रयोगे यदा वाक्यं कुर्मः तदानीं तवतु प्रत्ययः भवति, whereas when we use the sentence in कर्मणि तदानीं किं भवति? त प्रत्ययस्य उपयोगं वयं कुर्मः। तदानीं किं भवति? कर्तरि प्रयोगे क्रियापदं कर्तारम् अनुसरति, इन् कर्मणि प्रयोग क्रियापदं कर्मपदम् अनुसरति। एषः नियमः अस्माभिः स्मर्तव्यः, ज्ञातव्यश्च। सो एवं त तवतु इत्येतेषां तत्र अभ्यासं वयं कृतवन्तः। नेक्स्ट् वन् इस् तव्यत् एण्ड् अनियर्। यदा धातोः अनन्तरं तव्यत् अनियर् प्रत्ययौ भवतः तदानीं कथं रूपाणि भवन्ति इति चेत् गम् धातुः अस्ति, तव्यत् इति यदा प्रत्ययः भवति तदानीं तकारस्य लोपः भवति, गन्तव्य गम् इति अस्ति, अत्र किम् अस्ति? तकारः अस्ति इति कारणतः गन्, तत्र किं सन्धेः नियमानुगुणं वर्गस्य अन्तिमवर्णः नकारः तत्र आदेशः भवति, तदानीम् अत्र गन्तव्यः इति किम् अस्ति?
पुल्लिङ्गे अस्ति। एवमेव अनियर् अनियर् प्रत्ययः यदा भवति तदानीं रेफः रेफस्य लोपः भवति, अनीय इति अवशिष्यते। तदानीं गमनीय, गम् इति धातुः, गम् प्लस् अनीय, गमनीय इति रूपं प्राप्नुमः। गमनीयः, गमनीया, गमनीयम् इति तत्र किं रूपाणि, लिङ्गभेदे रूपाणि भवन्ति। सो लेट् अस् सी द एक्साम्पल्स् हियर्। पठति, पठ् इति धातुः, पठितव्या, अत्र सर्वत्र पुल्लिङ्गे एव रूपाणि मया प्रदर्शितानि। पठितव्यः, भवितव्यः, वन्दितव्यः, कर्तव्यः, स्मर्तव्यः, प्रष्टव्यः इति तव्यत् प्रत्यये सति रूपाणि भवन्ति। When we add aniyar pratyaya, then pathaniyah, bhavaniyah, vandaniyah, पठनीयः, भवनीयः, वन्दनीयः, करणीयः, स्मरणीयः, पृच्छनीयः इति तत्र अत्र करणीयः स्मरणीयः इत्यत्र नत्वं किमर्थं रेफः अत्र अस्ति इति, रेफः अस्ति इति कारणतः नत्वं भवति। स्मरणीयः करणीयः इति नत्वं भवति। एतानि सर्वाणि अपि पुल्लिङ्गे एव अत्र रूपाणि सन्ति। एवमेव यदि स्त्रीलिङ्गे पुनः नपुंसकलिङ्गे कथम् इति चेत् पठति इति अस्ति। किं भवति, आदौ तव्यत् रूपाणि पश्यामः। पठितव्यः, पठितव्या, पठितव्यम् इति तत्र रूपाणि भवन्ति। प्रेमा भगिनी। गच्छति, गन्तव्यः, गन्तव्या, गन्तव्यम्। खादति, खादितव्यः, खादितव्या, खादितव्यम्। धावति, धावितव्यः, धावितव्या, धावितव्यम्। पिबति, पातव्यः, पातव्या, पातव्यम्। नयति, नीतव्यः, नीतव्या, नीतव्यम्। शृणोति, श्रोतव्यः, श्रोतव्या, श्रोतव्यम्। धन्यवादः। धन्यवादः। कथं तत्र उदाहरणार्थं इफ् यू ऑब्जर्व हियर how the पठ is धातु, पठति is the क्रियापद, इकारः कथम् इति कदाचित् पठतव्यः इत्यपि भवेत् खलु इति कदाचित् भ्रमः भवेत्। So we have to remember the तुमुन् form. पठितुम् इति तुमुन् प्रत्ययस्य तत्र रूपं स्मरामः चेत् it will be easy to get the तव्यत् form. पठितुम्। गन्तुम् इति भवति, गन्तव्यः। खादितुं, खादितव्य, खादितव्यः। धावितुं, धावितव्यः। पातुम् इति पाधातोः पातुम् इति तत्र तुमुन् प्रत्ययरूपं यदि स्मरामः, पातुम्। नेतुम् इति भवति, नेतव्यः। श्रोतुं, श्रोतव्यः। एवं रूपेणापि यदि to identify what is the correct form, we can just remember the tumun forms and we can add the tavyat also. We can get to easy to identify the tavyat pratyaya also. So in the same way, patitavya, patitavyam, so the linga bheda will be there. Idanim tatra tavyat pratyayasya रूपाणि अस्माभिः दृष्टानि। अनियर् प्रत्यये कथं भवन्ति इति चेत् अनीय इति अवशिष्यते अनियर् प्रत्ययस्य योजनेन। तदानीं पठनीयः, पठनीया, पठनीयम् इति तत्र रूपाणि भवन्ति। एवमेव गम् धातोः इतरेषामपि रूपाणि कथं भवन्ति इति यू कैन आन्सर। अमिता भार्गव भगिनी। गच्छति, गमनीयः, गमनीया, गमनीयम्। खादति, खादनीयः, खादनीया, खादनीयम्। धावति, धावनीयः, धावनीया, धावनीयम्। पिबति, पिबनीयः, पिबनीया,
पिबनीयम् नयति नयनीयाः नयनीया नयनीयम् शृणोति शृणोनीयाः शृणोनीया शृणोनीयम् अस्तु तत्र अत्र रूपाणि पश्यामः वयं धन्यवादः भगिनी सो पा धातुः अस्ति अनीय इति भवति चेत् पानीयः पानीया पानीयम् इति भवति एवमेव श्रु इति धातुः श्रवण श्रु इत्यस्य श्रव इति तत्र अन्याः क्रियाः भवन्ति तदानीं श्रवणीयः श्रवणीया श्रवणीयम् इति रूपाणि भवन्ति सो अत्रापि यदा धातोः कृते तव्यत् अन्यर् प्रत्ययो भवतः तदानीमपि लिङ्गभेदः भवति इति अस्माभिः ज्ञातव्यम् एतौ कीदृशौ प्रत्ययौ इति चेत् विध्यर्थकौ प्रत्ययौ भवतः सो विधिलिङ्गलकारस्य यदा वाक्यानि वयं प्रयोगं कुर्मः तदानीं तत्परतया अस्य उपयोगः भवति सो बेसिकली द तव्यत् एंड अनियर् प्रत्ययस् हैपेन्स टू द ऑल धातु सर्वेषां धातूनाम् अयं प्रत्ययः भवति एतौ विध्यर्थकौ प्रत्ययौ इम्परेटिव् मूड् इट डिनोट्स इम्परेटिव् मूड् यदा प्रयोगावसरे अन्यर् प्रत्ययरूपाणि पुनः तुमुन् क्षम्यतां तव्यत् प्रत्ययरूपाणि कथं भवन्ति इति पश्यामः सो द विधिलिङ्ग् फार्म्स् आर् हियर् अहं पाठं पठेयम् अहम् इति यदि पुल्लिङ्गे अस्ति चेत् पठितव्यः इति भवति स्त्रीलिङ्गे अस्ति चेत् पठनीया पाठः पठितव्यः इत्येव भवति क्षम्यतां सो अहं पाठं पठेयम् अत्र कर्तरि वाक्यानि सन्ति सो वेन् द कर्तरि प्रयोगे विधिलिङ्गलकाररूपाणि भवन्ति तानि वाक्यानि यदा वयं कर्मणि परिवर्तयितुम् इच्छामः तदानीं तव्यत् अनियर् प्रत्ययोः उपयोगः भवति सो तव्यत् इन् कर्तरि विधिलिङ्गलकार and in karmani tavyat and aniyar pratyas so here if you observe balakah patham pathati aham क्षम्यताम् अहं पाठं पठेयम् इति वाक्यम् अस्ति तदानीं कर्मणि चेत् मया पाठः पठितव्यः किमर्थं पठितव्यः पाठ इति पुल्लिङ्गशब्दः अतः मया पाठः पठितव्यः अथवा पठनीयः इति भवति त्वं सेवां कुर्याः त्वया सेवा कर्तव्या त्वया सेवा करणीया इति उभयोर्मध्ये यत्किमपि एकं योजयितुं शक्नुमः एवमेव ते देवं पूजयेयुः तैः देवः पूजयितव्यः अथवा पूजनीयः ते इति किमस्ति बहुवचने अस्ति ते इति बहुवचने अतः तैः इति बहुवचनरूपं देवः देवम् इति द्वितीया विभक्ति देवः इति प्रथमा विभक्तौ भवति पूजयेयुः अत्र किमस्ति बहुवचने अस्ति किमर्थम् अत्र ते इति कर्ता बहुवचने अस्ति इति कारणतः पूजयेयुः इत्यपि बहुवचने अस्ति बट हियर इन कर्मणि the kriya pada follows karma pada so the karma pada is in ekavachana that's why pujayitavyah पूजनीयः इति भवति महिला सस्यं पालयेत् महिलया सस्यं पालयितव्यम् अथवा महिलया सस्यं पालनीयम् इति भवति एवं सम्पादकः लेखकं मिलेत् सम्पादकेन लेखकः मेलितव्यः अथवा सम्पादकेन लेखकः मेलनीयः इति तत्र तव्यत् अनियर् प्रत्ययोः उपयोगः एतौ उभावपि प्रत्ययौ विध्यर्थकौ and it is used in कर्मणि
सेण्टेन्सेस् एवं तव्यत् अनियर् प्रत्ययोः अभ्यासं वयं कृतवन्तः। इदानीं प्रश्नानाम् अवसरः। तत्र Q&A मध्ये ये स्थापिताः तदा तदा प्रायः कृतं मया। कथां श्रुत्वा श्रुत्वा निद्राति, कथां श्रावं श्रावं निद्राति इति शक्यते। श्रावं श्रावम् इति भवेत्। सो वन्दमानः वन्द्यमानः तस्य अपि समाधानं दत्तमस्ति। तत्र शत्रु पुनः शानच् प्रत्ययोजनेन तत्र रूपाणि भिन्नानि भवन्ति। सो when we use शत्रु प्रत्यय is happens for परस्मैपद धातु, शानच् for आत्मनेपद धातु। सो शत्रु प्रत्यये रूपाणां भेदः कथं शत्रु शानच् उभयोः इति चेत् पठन् पठन्ति पठत्, पठन् पठन्ति पठत् इति रूपाणि शत्रु प्रत्यये भवन्ति। शानच् मध्ये वन्दते आत्मनेपदे धातुः वन्दते इति अस्ति चेत् वन्दमानः वन्दमाना वन्दमानम् इति तत्र रूपाणि भवन्ति। पुस्तकं नयन् बालकः अपतत्, साधुवाक्यं। पुस्तकं नीयमानः बालकः अपतत्, उभयमपि साधु एव महोदय। तत्र नयन् इति नयति इत्यस्य किं भवति शत्रुप्रत्ययः यदा भवति नयन् इति भवति। एंड व्हेन द सेम नी धातोः कर्मणि नीयते इति भवति, यदा नीयते इति कर्मणि भवति तदानीं नीयमानः इति भवति। सो पुस्तकं नयन् बालकः अपतत् एंड पुस्तकं नीयमानः बालकः अपतत्, बोथ आर करेक्ट। सो फॉर तवतु प्रत्यय लिंग भेदास आर देयर, गतवान् गतवती गतवत्, that is explained. पृच्छति, पृच्छति इत्यस्य तवतु प्रत्यय कथं भवति, पृष्टवान् पृष्टवती पृष्टवत् इति तवतु प्रत्यय रूपाणि भवन्ति। त प्रत्यये पृष्टः पृष्टा पृष्टम् इति त प्रत्यये रूपाणि भवन्ति। अस्तु, इदानीं प्रश्नाः सन्ति चेत् हस्तं, so once I will lower all your hands, now you can raise your hand and ask the question. Rajaraman Mahodaya. Namo Namah. Namo Namah. Yes. Thank you for explaining that Tamun. Yeah. And second, this Bandamana, that past tense you are using, na? What is that? Ta and tavatu. Ta and tavatu. So can you give example of that lit lakara, the past tense on lit lakara? Which lakara is that? Past lakara tense? Will be lang lakara, Mahodaya. Lang lakara. So lang lakara and this one udharana, both if you compare na next class. So for example, balakaha shalam gacchati iti asti. So this is vartamana kala. When we use the lakara form, balakaha shalam agachat. Agachat. Balakaha shalam gatavan tavatu. So when we convert that into karmani, balakena shala gata. So somebody was telling that if you don't know that lit lakara, then you can use this form, which is very easy. When we don't know the lang lakara forms, we can use tavatu pratyaya, because it this ta and tavatu denotes bhutakala. That's why we can use. And second thing that tumun abhyaya hai, they are telling na tumun abhyaya. Abhyaya how it is, I have not understood. Abhyaya. Abhyaya means not changing, no? Trishulingeshu samanam bhavati. So linga bheda nasti. Linga bheda will not there for abhyaya. So there we have learned the karika like sadrisham trishulingeshu sarvasu cha vibhaktishu vachaneshu cha sarveshu yannav vyeti tadavyam. So sadrisham trishulingeshu, it will be same in all the gender. And vibhakti also? No. Vibhakti also same. There is no change in vibhakti and even in vachana. So yannav vyeti, which is not changing, that will be known as avyaya.
Avyaya. So this, So- can you give one example of this? Yes. Balakah patitum shalam gacchati. Correct. Balika patitum shalam gacchati. Mitram patitum shalam gacchati. So in all three sentences, the pat dhatu tumun with tumun pratyaya, it is same. Same. Like that, balakaha. Patitum shalam Patitum gachanti. shalam gacchati. Like that. Yes. So it's very easy to use that because Yes. there is avyaya. Yes. Dhanyawadaha. Jyotsna Bhagini. नमस्ते महोदये Namaste. भवती उक्तवती श्रावं श्रावं निद्रां कृतवती तत् सम्यक् नमुल् प्रत्ययमिति कृतन्तमिति परन्तु तत्र श्रावं श्रावं शत्रन्तम् इव न खलु नास्ति भगिनि. श्रावं श्रावम् इत्युक्ते तत्र कीदृशं नमुल् प्रत्ययः अर्थम् after repeatedly hearing the story like that. And it will be past tense. Not like past tense or present tense. Gatavan kim. For example, we can use in all the kim. All kala. Any kalam. Shravam shravam gacchami. Api samyak va? Shravam shravam shrunomi. Kshamitam. Shravam shravam pashyami. Shravam shravam drishtavan or drishtavati. Shravam shravam drakshyati. Means again and again I heard. Yes. Okay. Astu. Dhanyavadah. Dhanyavadah. Usha Bhagini. Guruji, I was very much afraid of Shatru and Shana. You explained it very well because I joined very lately. 1 month before only I joined. And one more thing I wanted to tell you that this stuti and all you have given in the ad, no? I won't be able to enroll in that. Can you please enroll it for me? Stuti I did not get, Bhagini. That ad has come, no, ma'am? This Bhagavata Bhava, right? So you can... I won't be able to enroll that. Unable to do that. The course which is starting on Saturday, is that course? Yeah, that is what... You can contact the customer seva team, Bhagini. They will help you in this way. अच्छी बात है. तो उनसे पूछेगा तो वो कर लेंगे ना? हाँ जी. अच्छी. हम उसके लिए if I want to donate, so how to do it? That also, that link also I need, ma'am. They will inform you, Bhagini. If you call and ask them, they will inform you. Okay. Dhanyavadaha, Guruji. Dhanyavadaha. Namaste. Shubha Lakshmi Bhagini. Namaskaraha Acharya. Namaste. अद्य इदानीं प्रथमं स्लैड् मध्ये वन्दन् इति अस्ति. तत्र वन्दते धातुः आत्मनेपदी खलु. तत्र प्रत्ययः कथम् आगच्छति? वन्दन् इति अस्ति. तत्र वन्दमानः भवति खलु. प्रथम स्लैड् अवगतम्. आम्, सम्यक् भगिनि. अहं परिवर्तयिष्यामि तत् तर्हि. अस्तु धन्यवादः. तदेव. धन्यवादः. अमिता भगिनी. नमो नमः. गतः प्रयोगः only for कर्मणि प्रयोगा we use गतः, or we can use for active too, we can use कर्तरि प्रयोगा also. For कर्तरि, no. For कर्तरि we have to use tavatu. For कर्मणि ta pratyaya. So gatavan is for kartari, gataha is for karmani. This is compulsory rule. Yes, Bhagini. Dhanyavadah. Nalini Bhagini. Kshamyata. Srinivas Rao Mahodaya. Namaste, madam. How to find out this Chatru Chasanach Pratyaya? It is Chatru Chasanach. How can we distinguish this one? So for ana, whenever you see in the words
mana, like ana, mana, mana, like that, then that will be the shanach pratyaya. Acha. So an or anti at iti atra bhavati, tat shatra pratyaya bhavati. Pathan, gachan, likhan. So in the Gita also, if we remember the shloka, Pashyan Shrunvan Prishan Jighan, Ashnan Gachan Swapan Shwasan. So there all the forms are in Shatranta only. Acha. Like that Thank we you, can madam. identify. Dhanyavadaha. Thank you. Dhanyawad. So last question from Nalini Bhagini. Namaste, Bhagini. Namaste. That Tavyat and Aniyar you told imperative mode. What is that pratyaya something you told? Vidyartava. What is that? Vidyartaka. Vidyartaha. Vidyartaka pratyaya. Vidyartaka pratyaya. Astu. धन्यवादः भगिनी. प्रायः अन्येषाम् उत्तराणि तत्र उक्तानि. तर्हि अभ्यासं कुर्मः. पुनः अग्रिम इतोपि केचन अंशाः सन्ति, केचन प्रत्ययाः सन्ति, तान् अग्रिमासु कक्षासु पश्यामः. धन्यवादः. राम राम राम.